श्री परमात्मने नमः। श्री गोपाल सहस्रनाम स्तोत्रम्। पार्वत्युवाच कैलासशिखरे रम्ये गौरी पृच्छति शङ्करम् ब्रह्माण्डाखिलनाथस्त्वं सृष्टिसंहारकारकः त्वमेव पूज्यसे लोकैर्ब्रह्मा विष्णुसुरादिभिः नित्यं पठसि देवेश कस्य स्तोत्रं महेश्वरः आश्चर्यमिदमत्यन्तं जायते मम शङ्कर तत्प्राणेश महाप्राज्ञ संशयं छिन्द्य शङ्कर। श्रीमहादेव उवाच धन्यासि कृतपुण्यासि पार्वती प्राणवल्लभे रहस्यादिरहस्यं च यत्पृच्छसि वरानने स्त्री स्वभावान् महादेवी पुनस्तं परिप्रच्छसि गोपनीयं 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 प्रयत्नतः दत्ते च सिद्धिहानिः स्यात् तस्मात् यत्नेन गोपयेत् इदं रहस्यं परमं पुरुषार्थप्रदायकम् धनरत्नौदमाणिक्य तुरङ्गमगजादिकं ददाति स्मरादेव महामोक्षप्रदायकम् तत्तेऽहं सम्प्रवक्ष्यामि शृणुष्वावहिता प्रिये योऽसौ निरञ्जनो देवश्चित्तरूपी जनार्दनः संसारसागरोत्तार कारणाय सदा नृणां श्रीरङ्गादिकरूपेण त्रैलोक्यं व्यापतिष्ठति ततो लोका महामूढा विष्णुभक्तिविवर्जिताः निश्चयं नाधिगच्छन्ति पुनर्नारायणो हरिः निरञ्जनो निराकारो भक्तानां प्रीतिकामदः वृन्दावनविहाराय गोपालं रूपमुद्वहम् मुरलीवादनाधारी राधायै प्रीतिमावहम् अंशांशेभ्यः समुन्मील्य पूर्णरूपकलायुतः श्रीकृष्णचन्द्रो भगवान् नन्दगोपावरोद्यतः धरणीरूपिणी माता यशोदानन्ददायिनी द्वाभ्यां प्रयाचितो नाथो दैवक्यां वसुदेवतः ब्रह्मण्याभ्यर्थितो देवो देवैरपि सुरेश्वरी जातवन्या मुकुन्दोऽपि मुरली वेदरेचिका तया सार्धं वचः कृत्वा ततो जातो महीतले संसारसार सर्वस्वं श्यामलं महदुज्ज्वलम् एतज्ज्योतिरहं वेद्यं चिन्तयामि सनातनम् गौरतेजो विनायस्तु श्यामतेजः समर्चयेत् जपेद्वा ध्यायते वापि स भवेत् पातकी शिवे सा ब्रह्महासुरापि च स्वर्णस्तेयी च पञ्चकम् एतैर्दोषैर्विलिप्येद तेजो भेदान् महेश्वरी तस्मात् ज्योतिर्भूतवेधा राधा माधवरूपकम् तस्मादिदं महादेवी गोपालेनैव भाषितम् दुर्वाससो मुनिर्मोहे कार्तिक्यां रासमण्डले ततः पृष्टवती राधा सन्देहं भेदमात्मनः निरञ्जनात् समुत्पन्नं राधा मायाधीपं जगन्मये श्रीकृष्णेन ततः प्रोक्तं राधायै नारदाय च ततो नारदतः सर्वं विरला वैष्णवास्तथा कलौ जानन्ति देवेशी गोपनीयं प्रयत्नतः शठाय कृपणायाथ दाम्भिकाय सुरेश्वरी ब्रह्महत्यामवाप्नोति तस्माद्यत्नेन गोपयेत् अथ विनियोगः ओमस्य श्री गोपाल सहस्रनाम स्तोत्रमन्त्रस्य श्रीनारद ऋषिः अनुष्टुप् छन्दः श्री गोपालो देवता कामो बीजं मायाशक्तिः चन्द्रः कीलकं श्रीकृष्णचन्द्रभक्तिरूपफलप्राप्तये श्री गोपाल सहस्रनाम स्तोत्र जपे विनियोगः करन्यासः ओम क्लाम अंगुष्ठाभ्यां नमः ओम क्लीं तर्जनीभ्यां नमः ओम क्लूं मध्यमाभ्यां नमः ओम क्लीं अनामिकाभ्यां नमः ओम क्लूं कनिष्ठिकाभ्यां नमः ओम क्लः करतलकरपृष्ठाभ्यां नमः हृदयाद्यङ्गन्यासः
ओम क्लां हृदयाय नमः। ओम क्लीं शीर्षे स्वाहा। ओम क्लूं शिखायै वषट। ओम क्लीं कवचाय हुं। ओम क्लूं नेत्रत्राय वौखट। ओम क्लः अस्ताय फट्ट। अथ ध्यानम्। कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणि फुल्लेन्दीवरकान्तिबिन्दुवदनं वरहावतंसप्रियं श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनामनयनोत्पलार्चिततनुं गोपसङ्गावृतं गोविन्दं कलवेणुवादनपरं दिव्याङ्गभूषं भजे। श्री गोपाल सहस्रनाम स्तोत्र। ओम क्लीं देवः कामदेवः कामबीज शिरोमणिः श्री गोपालो महीपालः सर्ववेदांगपारगः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतो मुखः आदिकर्ता महाकर्ता महाकालः कृतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः मत्स्यो भीमः कुहू भर्ता हर्ता वाराह मूर्तिमान् नारायणो हृषीकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः शर्वरी प्रियकारकः कमलामुखलोलाक्षः पुण्डरीकशुभावहः दुर्वासाः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादि गोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरोदो देवो हलिदुर्दुममर्दनः सहस्राक्षपुरीभेत्ता महामारी विनाशनः शिवः शिवतमो भेत्ता बलाराति प्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधीः श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृन्दापतिः कुलग्रामी भ्रामी ब्रह्म सनातनः रेवती रमणो रामश्चञ्चलश्चारुलोचनः रामायण शरीरोऽयं रामी रामः श्रियः पतिः शर्वरः शर्वरी सर्वः सर्वत्र शुभदायकः राधा राधयितो राधी राधा चित्तप्रमोदकः राधारति सुखोपेतो राधा मोहन तत्परः राधा वशीकरो राधा हृदयाम्बोज षट्पदः राधा लिंगन सम्मोहो राधा नर्तन कौतुकः राधा संजात संप्रीति राधा काम फलप्रदः वृंदापतिः शोकनिधिः कोकशोक विनाशकः चन्द्रापतिश्चन्द्रपतिश्चन्दकोदण्डभञ्जनः रामो दाशरथिः रामो भृगुवंशसमुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्धभञ्जनः वृषभानुर्भवो भावो काश्यपिः करुणानिधिः कोलाहलो हलिहाली हेली हलधर प्रियः राधामुखाब्जमार्दण्डो भास्करो रविजो विदुः विधिर्विधाता वरुणो वारुणो वारुणी प्रियः रोहिणी हृदयानन्दी वसुदेवात्मजो बलि नीलाम्बरो रोहिण्येयो जरासन्दवधो मरः नागो नवाम्बो विरुधो वीरः वरदो बलि गोपथो विजयी विद्वान् शिपिविष्टः सनातनः परशुराम वचोग्राही वरग्राही सिगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः
वीरपत्नी यशस्त्राता जरा व्याधि विधातकः द्वारकावास तत्त्वज्ञो हुताशन वरप्रदः यमुना वेग संहारी नीलांबरधरः प्रभुः विभुः शरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंश विनाशनः वामनो वामनीभूतो वमनो वमनारुहः यशोदानन्दनः कर्ता यमलार्जुन मुक्तिदः उलूखली महामानी दामवध्या वही समी भक्तानुकारी भगवान केशवोचलधारकः केशिहा मधुहा मोहि वृषासुरविधातकः अघासुरविनाशी च पूतना कुब्ज विनोदी भगवान कंस मृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो मेधव मेघवान कंदर्पकोटिलावण्यस् चंद्रकोटि सुशीलतः रविकोटि प्रतीकाशो वायुकोटि बलाप्रदः ब्रह्मा ब्रह्मांडकर्ता च कमलावांछितप्रदः कमला कमलाक्षश्च कमलामुखलोलुपः कमलावृतधारी च कमलावह पुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारी सुरत्राता मारीचक्षोभकारकः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतारनन्दकरो रामो वीरो वारिधिबन्धनः खरदूषणसंहारी साकेतपुरवासनः चन्द्रावलीपतिः कूलः केशी कंसवधो मरः माधवो मधुहा माध्वी माध्वी को माधवो मधुः मुञ्जाटवीगाहमानो धेनुकारिर्धरात्मजः वंशीवटविहारी च गोवर्धनवनाश्रयः तथा तालवनोद्देशी भाण्डीरवनशङ्खः तृणावर्तकथाकारी वृषभानुसुतापतिः राधाप्राणसमो राधा वदनाब्ज मधुव्रतः गोपीरञ्जनदैवज्ञो लीलाकमलपूजितः क्रीडाकमलसन्दोः गोपिका प्रीतिरञ्जनः रञ्जनो रञ्जनो रङ्गो रङ्गी रङ्गमहीरुहः कामः कामारिभक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नदी पवनवल्लभः पद्मनाभः पुरञ्ज्येष्ठो ब्रह्मा रुद्रो भूषणः गणानां त्राणकर्ता च गणेशो गृहिलो ग्रही गणाशयो गणाध्यक्षः क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरावल्लभोधुरी भ्रमणः कुन्तली कुन्ती सुतरक्ष्ये महामखी यमुना वरदाता च काश्यपस्य वरप्रदः शङ्खचूडवदोद्यामी गोपीरक्षण तत्परः पाञ्चजन्यकरो रामी त्रिमातिरामी वनजो जयः फाल्गुनः फाल्गुनसखो वराधावदकारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसुरो भामो भामको भ्रामको हरिः सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो वनमाला विभूषणः कालीदाम सौभाग्यो जालंधर विनाशनः शूरः सूर्यो मृकण्डश्च भास्करो विश्वपूजितः रविस्तमोहाविन्निश्च वाडवो वडवानलः दैत्यदर्प विनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो वृन्दानाथो वरोधकः प्रपंची पंचरूपश्च लता गुल्मश्च गोपतिः गंगा च यमुना रूपो गोदा वेत्रवती तथा कावेरी नर्मदा तापी गंडकी सरयुस्तथा राजसंस्थापनः सन्ति संगांगी सर्वलोचनः
सुधामयो मृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुः सुचिपतिः वंशी वंशधरो लोको विलोको मोहनाशनः रवरावो रवो रावो बालो बालबलाहकः शिवो रुद्रो नलो नीलो लाङ्गली लङ्गलाशयः पारदः पवनो हंसो हंसारूढो जगत्पतिः मोहिनी मोहनो माये महामायो महामघि वृषो वृषा कपिः कालः काली दमनकारकः कुब्जा भाग्यप्रदो वीरो रजकक्षयकारकः कोमलो वारुणो राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्टि परिमहः शङ्खधारी कृपाकारी राधारमणसुन्दरः द्वादशारण्यसम्भोगी शेषनागफलालयः कामः श्यामः सुखः श्रीदः श्रीपतिः श्रीनिधिः कृतिः हरिर्हरो नरो नारो नरोत्तम सुप्रियः गोपालिर्चित्तहर्ता च कर्ता संसारतारकाः आदिदेवो महादेवो देव्यो गौरी गुरुनाशयः साधुर्मधुरविधुर्धाता भ्राता क्रूरपरायणः रोलम्बी च हयग्रीवो वनरारिर्वनाशयः वनं वनी वनाध्यक्षो महावृन्द्यो महामुनि स्यमन्तकमणिप्राज्ञो विज्ञो विघ्नविधातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धि वार्धिन्यः सुमुखप्रियः वर्धितो वर्धको वृद्धो वृन्दारकजनप्रियः गोपालरमणी भर्ता साम्बकुष्ठ विनाशनः रुक्मिणी हरणः प्रेम प्रेमी चन्द्रावलीपतिः श्रीकर्ता श्रीविश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः स्वहासेयसं शिवः भद्रं भावुकं भविकं शुभम् शुभात्मकः शुभः शास्ता प्रशास्ता मेघनादः ब्रह्मण्यदेवो दीनानाम् उद्धारकरक्षणः कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादनकः किली मिली हिली गिली गोली गोलो गोलालयो गुली गुग्गली मारकी शाखी वटः पिप्पलकः कृति मलेक्षः कालहर्ता च यशोदा यश एव च अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः हंसो नारायणो लीलो नीलो भक्तिपरायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्रांशुर्महाबाहुर्वीरबाहुर्मदोदधिः समुद्रोब्धीरकूपारः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञा परिपालकः सदा रामः कृपारामो महारामो धनुर्धरः पर्वताकारो गयो गेयो द्विजप्रियः कम्बलाश्वतरो रामो रामायण प्रवर्तकः द्योर्दिवो दिवसो दिव्यो भव्यो भावी भयापहः पार्वती भाग्यसहितो भ्राता लक्ष्मी विलासवान् विलासी साहसी सर्वी गर्वी गर्वितलोचनः मुरारिर्लोकधर्मज्ञो जीवनो जीवनान्तकः यमो यमादिर्यमनो यामी याम विधायकः वंसुली पांसुः पाण्डुर अर्जुन वल्लभः ललिताश्चन्द्रिका माली माली मालाम्बुजाशयः अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणिः प्रभुः मणिर्दिनमणिश्चैव केदारो बदराशयः बदरी वनसम्प्रीतो व्यासः सत्यवती सुतः अमारा निहरन्ता च सुधा सिन्धुरविधूदयः चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीदः श्रीदेवो देवकी सुतः
श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो देवद्वेद्यो दयानिधिः भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणानन्तो निर्विकल्पो निरञ्जयः निराधारो निराकारो निराभासो निराशयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मधुरापतिः नन्दगोपकुमारार्यो नवनीताशनः प्रभुः पुराणपुरुषः श्रेष्ठः शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्ररथः सारङ्गपाणिः चतुर्भुजः गदाधरः सुराद्यन्नो गोविन्दो नन्दकायुधः वृन्दावनचरः शूरिर्वेणुदावविशारदः तृणावर्तान्तको भीमो साहसो बहुविक्रमः सकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसंघातः पूतनारिर्केसरी पितामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभुः प्राज्ञो प्रत्यर्कः स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवता गुरुः क्षीराब्धिशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः धात्रीपत्तिरमेयात्मा चन्द्रशेखरपूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्रकीर्तनः कोटिमन्मथसौन्दर्यो जगन्मोहनविग्रहः मन्दस्मिततमो गोपो गोपिका परिवेष्टितः फुल्लारविन्दनशयनश्चाणुराङ्घ्रिनिसूदनः इन्द्रिवरदलश्यामो बर्हिवर्हावतंसकः मुरलीनिनाह्लादो दिव्यमालाम्बराशयः सुकपोलयुगः शुभ्रो युगलः सुललाटकः कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्ष्मणः पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुर्बहिर्हणः किरीटकुण्डलः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णचन्द्रविभाननः समस्तजगदानन्दः सौन्दर्यो श्लोकनन्दनः यमुनातीरसञ्चारी राधामन्मथवैभवः गोपनारीप्रियोदान्तो गोपीवस्त्रापहारकः शृङ्गारमूर्ति श्रीधाम तारको मूलकारणं सृष्टिसंरक्षणोपायः क्रूरासुरविभुञ्जनः नरकासुरहारी च महामुरारिर्वेरमर्दनः आदितेयप्रियो दैत्य भीकरश्चेन्दुशेखर जरासन्धकुलध्वंसी कंसारातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमणः सत्य भामा जाम्बवती प्रियः मित्रविज्ञानाग्निजीते लक्ष्मणा समुपासितः सुधाकराकुले जातो नन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थितः भद्रासूर्यसुतानाथो लीलामानुषविग्रहः सहस्रषोडशस्त्रीशो भोगमोक्षैकदायकः वेदान्तवेद्यः संवेद्य वेद्यो ब्रह्माण्डनायकः गोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान्य सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो धुरन्धरः महानुभावः कैवल्य
दायको लोकनायकः आदिमध्यान्तरहितः शुद्ध सात्विक विग्रहः असमानः समस्तात्मा शतारण्यागणवर्तलः उत्पत्तिस्थितिसंहार कारणं सर्वकारणं गंभीरं सर्वभावज्ञः सच्चिदानंद विग्रहः विश्वक्सेनः सत्यसंगः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसंगः सर्वधर्मपरायणः आपन्नार्ति प्रशमनो द्रौपदीदानरक्षकः कंदर्पजनकः प्राज्ञो जगन्नाटकवैभवः भक्तिवश्यो गुणातीतः सर्वैश्वर्यप्रदायकः दमघोषो शुतद्वेषे बाणबाहु विखण्डनः भीष्म भक्तिप्रदो दिव्यः कौरवान्वयनाशनः कौन्तेय विप्रबन्धुश्च पार्थस्यानन्दसारथि नारसिंहो महावीरः सत्तं जातो महाबलः प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः उपेन्द्र इन्द्रावरजो वामनो बलिबन्धनः गजेन्द्रवरदः स्वामी सर्वदेव नमस्कृतः शेषपर्यङ्कशयनो वैनतेय रथोजयी अव्याहतबलवैश्वर्य सरसम्पन्नः पूर्णमानसः योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगी हृतपङ्कजावासो योगमाया समन्वितः नादबिन्दुकलातीतश्चतुर्वर्णफलप्रदः सुषुम्ना मार्गसञ्चारी देहस्यान्तरसंस्थितः देहेन्द्रियमनः प्राण साक्षी चेतः प्रदायकः सूक्ष्मः सर्वगतो देहि ज्ञानदर्पणगोचरः तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपासितः ब्रह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो गतक्रमः श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभुः सहस्राक्षः सहस्रपाद समस्त भुवनाधारः समस्त प्राणरक्षकः समस्त सर्वभावज्ञो गोपिका प्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलः व्यूहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः पूर्णानन्दधनीभूति गोपवेशधरो हरिः कपालकुसुमश्यामः कोमलः शान्तिविग्रहः गोपाङ्गनावृतोऽनन्तो वृन्दावनसमाश्रयः वेणुवादरतः श्रेष्ठो देवानां हितकारकः बालक्रीडा समासक्त्यो नवनीतस्य तस्करः गोपालकामिनी जारश्चोरजार शिखामणिः परमं ज्योतिः पराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्याप्तो लोकव्यापको लोकपावनः सप्तकोटि महामन्त्र शेखरो देवशेखरः विज्ञान ज्ञान संपन्नस्तेजो राशिर्जगदपतिः भक्तलोक प्रसन्नात्मा भक्तमन्दार विग्रहः भक्तदारिद्र्य दमनो भक्तानां प्रीतिकामदः भक्ताधीनमनाः पूज्यो भक्तलोक शिवकरः भक्ताभीष्टप्रदः सर्व भक्ताद्योतनिकृन्तनः अपार करुणा सिंधुर भगवान भक्तवत्सलः। ओम जय जय श्री सम्मोहन तंत्रे पार्वती ईश्वर संवादे श्री गोपाल सहस्रनाम स्तोत्र।